अद वेङ्कटेश्वरवज्रकवचस्तोत्रः। मार्कण्डेय उवाच नारायणं परं ब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयं प्राणं रक्षतु मे हरिः। आकाशराक्षुतानाथ आत्मानं मे सदावतुः देवदेवोत्तमक्मायद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु अङ्गाम्बां जानिरीश्वरः पालयेन्मामकं सदा कर्मसाफल्यं न प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठे नित्यं मृत्युतरति निर्भयः इति मार्कण्डेयकृत श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रसमाप्तः।